चतुस्त्रिंशः सर्गः रावणशङ्खानिवारणम्। तस्यास्तद्वचनम् श्रुत्वा हनुमान् हरियूथपः दुःखाद्दुःखाभिभूतायाः सान्त्वमुत्तरमब्रवीत्। अहम् रामस्य सन्देशात् देवि दूतस्तवागतः वैदेही कुशली रामः त्वाम् च कौशलमब्रवीत्। यो ब्राह्ममस्त्रम् वेदांश्च वेदविदाम् वरः स त्वाम् दाशरथी रामो देवि कौशलमब्रवीत्। लक्ष्मणश्च महातेजा भर्तुस्तेऽनुचरप्रियः कृतवान् शोकसन्तप्तः शिरसा तेऽभिवादनम्। सातयोः कुशलम् देवी निशम्य नरसिंहयोः प्रीतिसंहृष्ट सर्वाङ्गी हनुमन्तम् अथाब्रवीत्। कल्याणी बत गाथेयम् लौकिकी प्रतिभाति मा येति जीवन्तमानन्दो नरम् वर्षशतादपि। तया समागते तस्मिन् प्रीतिरुत्पादिदाद्भुता परस्परेण चालापम् विश्वस्तौ तौ प्रचक्रतुः। तस्यात्तद्वचनम् श्रुत्वा हनुमान् हरियूथपः सीतायाः शोकदीनायाः समीपमुपचक्रमे। यथा यथा समीपम् स हनुमान्नुपसर्पति तथा तथा रावणम् सा तम् सीता परिशङ्कते। अहो दिग्दुष्कृतमिदम् कथितम् हि यदस्य मे रूपान्तरमुपागम्य स एवायम् हि रावणः। तामशोकस्य शाखाम् सा विमुक्त्वा शोककर्षिता तस्यामेवानवद्याङ्गी धरण्याम् समुपाविशत्। हनुमानपि दुःखार्ताम् ताम् दृष्ट्वा भयमोहिताम् अवन्दत महाबाहुः ततस्ताम् जनकात्मजाम्। सा चैनम् भयवित्रस्ता भूयो नैवाभ्युधैक्षता तम् दृष्ट्वा वन्दमानम् तु सीता शशिनिभानना। अब्रवीद्दीर्घमुच्छ्वस्य वानरम् मधुरस्वरा मायाम् प्रविष्टो मायावी यदि त्वम् रावणस्वयम् उत्पादयसि मे भूयः सन्तापम् तन्न शोभनम्। स्वम् परित्यज्य रूपम् यः परिव्राजकरूपधृत् जनस्थाने मया दृष्टः त्वम् स एवासि रावणः। उपवासकृशाम् दीनाम् कामरूपनिशाचरा सन्तापयसि माम् भूयः सन्तप्ताम् तन्न शोभनम्। अथवा नैतदेवम् हि यन्मया परिशङ्कितम् मनसो हि मम प्रीतिः उत्पन्ना तव दर्शनात्। यदि रामस्य दूतस्त्वम् आगतो भद्रमस्तु ते पृच्छामि त्वाम् हरिश्रेष्ठ प्रिया रामकथा हि मे। गुणान् रामस्य कथय प्रियस्य मम वानर चित्तम् हरसि मे सौम्य नदीकूलम् यथारयः। अहो स्वप्नस्य सुखता याहमेवम् चिराहृता प्रेषितम् नाम पश्यामि राघवेण वनौकसम्। स्वप्नेऽपि यद्यहम् वीरम् राघवम् सह लक्ष्मणम् पश्येयम् नावसीदेयम् स्वप्नोऽपि मम मत्सरी। नाहम् स्वप्नमिमम् मन्ये स्वप्ने दृष्ट्वा हि वानरम् न शक्योऽभ्युदयप्राप्तुम् प्राप्तश्चाभ्युदयो मम। किं नु स्याच्चित्तमोहोऽयम् भवेद्वातगतिस्त्वियम्। उन्मादजो विकारो वा स्यादियम् मृगतृष्णिका अथवा नायमुन्मादो मोहोऽप्युन्मादलक्षणः। सम्बुध्ये चाहमात्मानम् इमम् चापि वनौकसम् इत्येवम् बहुधा सीता सम्प्रधार्य बलाबलम्। रक्षसाम् कामरूपत्वात् मेनेतम् राक्षसाधिपम्। एताम् बुद्धिम् तदा कृत्वा सीता सा तनुमध्यमा न प्रतिव्याजहाराथ वानरम् जनकात्मजा। सीतायाश्चिन्तितम् बुद्ध्वा हनुमान् मारुतात्मजः श्रोत्रानुकूलैर्वचनैः तदा ताम् सम्प्रहर्षयत्। आदित्य इव तेजस्वी लोककान्तः शशी यथा राजा सर्वस्य लोकस्य देवो वैश्रवणो यथा विक्रमेणोपपन्नश्च यथा विष्णुर्महायशाः सत्यवादी मधुरवाक् देवो वाचस्पतिर्यथा
रूपवान् सुभगः श्रीमान् कन्दर्प इव मूर्तिमान् स्थानक्रोधप्रहर्ता च श्रेष्ठो लोके महारथः बाहुच्छायामवष्टब्धो यस्य लोको महात्मनः अपकृष्याश्रमपदात् मृगरूपेण राघवम् शून्ये येनापनीतासि तस्य द्रक्ष्यसि यत्फलम् न चिराद् रावणम् संख्ये यो वधिष्यति वीर्यवान् रोषप्रमुक्तैर्षुभिः ज्वलद्भिरिव पावकैः तेनाहम् प्रेषितो दूतः त्वत्सकाशम् इवागतः त्वद्वियोगेन दुःखार्तः स त्वाम् कौशलमब्रवीत् लक्ष्मणश्च महातेजाः सुमित्रानन्दवर्धनः अभिवाद्य महाबाहुः स त्वाम् कौशलमब्रवीत् रामस्य च सखा देवी सुग्रीवो नाम वानरः राजा वानरमुख्यानाम् स त्वाम् कौशलमब्रवीत् नित्यम् स्मरति ते रामः स सुग्रीवः स लक्ष्मणः दिष्ट्या जीवसि वैदेही राक्षसीव शमागता न चिराद्रक्ष्यसे रामम् लक्ष्मणम् च महाबलम् मध्ये वानरकोटीनाम् सुग्रीवम् चामितौजसम् अहम् सुग्रीवसचिवो हनुमान्नाम वानरः प्रविष्टो नगरीम् लङ्काम् लङ्घयित्वा महोदधिम् कृत्वा मूर्ध्नि पदन्यासम् रावणस्य दुरात्मनः त्वाम् द्रष्टुमुपयातोऽहम् समाश्रित्य पराक्रमम् नाहमस्मि तथा देवी यथा मामवगच्छसि विशङ्का त्यज्यतामेषा श्रद्धत्स्व वदतो मम इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये 24सहस्रिकायाम् संहितायाम् सुन्दरकाण्डे रावणशङ्कानिवारणम् नाम 34 सर्गः।